वृकमृगमुनिमोहिन्यम्बरीशादिवृत्ते श्वयितव हि महत्त्वं सर्वशर्वादिचैत्रं स्थितमिह परमात्मन्निष्कलार्वागभिन्नं किमपि यदवभातं तद्विरूपं तदैव मूर्तित्रयेश्वर सदाशिव पञ्चकं यत् प्राहुः परात्मवपुरेव सदाशिवोऽस्मिन् तत्रेश्वरस्तु सविकुण्ठपदस्वमेव त्रित्वं पुनर्भजसि सत्यपदे त्रिभागे तत्रापि सात्विकतनुं तव विष्णुमाहुः धाता तु सत्त्वविरलो रजसैव पूर्णः सत्त्वोत्कटत्वमपि जास्ति तमो विकारा चेष्टाधिकं च तव शङ्करनाम्निमूर्तौ तञ्च त्रिमूर्त्यतिगतं परपूरुषं त्वां सर्वात्मनापि खलु सर्वमयत्वहेतोः शंसन्त्युपासनविदो तदपि स्वतस्तु स्वद्रूपमित्यतिदृढं बहुना प्रमाणम् श्रीशङ्करोऽपि भगवान् सकलेषु तावत् स्वामीव मानयति यो न हि पक्षपाती त्वन्निष्टमेव स हि नाम सहस्रकादि व्याख्यद्भवस्तुतिपरश्च गतिं गतोऽन्ते मूर्तित्रयातिगमुवाच च मन्त्रशास्त्रस्यादौ कलाय सुषुमं सकलेश्वरं त्वां ध्यानं च निष्कलमसौ प्रणवे खलूक्त्वा त्वामेव तत्र सकलं निजगादनान्यं समस्तसारे च पुराणसङ्ग्रहे विंसंशयं त्वन्महिमैव वर्ण्यते त्रिमूर्तियुक्सत्यपदत्रिभागतः परं पदन्ते कथितं न शूलिनः यद्ब्राह्मकल्पैः भागवत द्वितीय स्कन्धोदितं वपुरनावृतमीशधात्रे तस्यैव नाम हरिशर्वमुखं जगाद श्रीमाधव शिवपरोऽपि पुराणसारे ये स्वप्रकृत्यनुगुणा गिरिशं भजन्ते तेषां फलं हि दृढयैव तदीयभक्त्या व्यासो हि तेन कृतवानधिकारिहेतोः स्कान्दादिकेषु तव हानिवचोक्तवादैः भूतार्थकीर्तिरनुवादविरुद्धवादौ त्रेदार्थवादगतयः खलु रोचनार्थाः स्कान्दादिकेषु बहवोऽत्र विरुद्धवादाः सत्त्वामसत्त्वपरिभूत्युपशिक्षणाद्याः यत्किञ्चिदप्यविदुषापि विभो मयोक्तं तन्वन्त्रशास्त्रवचनाजविदृष्टमेव व्यासोक्तिसारमय भागवतोपगीता क्लेशान् विधूय कुरु भक्तिभरं परात्मान् क्लेशान् विधूय कुरु भक्ति परं परात्मन् वृकमृगमुनिमोहिन्यम्बरीशादिवृत्ते श्वयितव हि महत्त्वं सर्वशर्वादिचैत्रं स्थितमिह परमात्मन्निष्कलार्वागभिन्नं किमपि यदवभातं तद्विरूपं तदैव मूर्तित्रयेश्वर सदाशिव पञ्चकं यत् प्राहुः परात्मवपुरेव सदाशिवोऽस्मिन् तत्रेश्वरस्तु सविकुण्ठपदस्वमेव त्रित्वम्